శ్రీ సుబ్రహ్మణ్య అష్టోత్తర శతనామ స్తోత్రం వినిపిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి. స్కందో గుహః షణ్ముఖశ్చ పాలనేత్రసుతః ప్రభుః పింగళః కృత్తికాసూనుః సిఖివాహో ద్విషద్భుజः ద్విషన్నేత్రः శక్తిధరः ऋषितास प्रभञ्जनः तारकासुर संहारी रक्षो बलविमर्दनः मत्तः प्रमत्तः उन्मत्तश्च सुरसैन्यसुरक्षकः देवसेनापतिः प्राज्ञः कृपालुः भक्तवत्सलः उमासुतः शक्तिधरः कुमारः क्रौञ्चधारणः सेनानी अग्निजन्मा च विशाखः शङ्करात्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अनन्तशक्तिः रक्षोभ्यो अनन्तशक्तिः अक्षोभ्यः पार्वती प्रियनन्दनः गङ्गासुतः सरोद्भूतः आहूतः पावकात्मजः जृम्भः प्रजृम्भः उज्जृम्भः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्णः पञ्चवर्णः प्रजापतिर्हर्पतिः अग्निगर्भः शमीगर्भो विश्वरेताः सुरारिः हरिद्वर्णः शुभकरः वटुश्च वटुवेशभृत् पूषागभस्तिः गहनः चन्द्रवर्णः कलाधरः मायाधरो महामायी कैवल्यः शङ्करात्मजः विश्वयोनिः अमेयात्मा तेजोनिधिः अनामयः परमेष्टि परब्रह्मा वेदगर्भो विराट्सुतः पुलिन्दकन्या भक्ता च महासारस्वतावृतः आश्रिताखिलदाता च चोरघ्नो रोगनाशनः अनन्तमूर्तिः आनन्दः शिखण्डीकृतकेतनः डम्भः परमडम्भश्च महाडम्भो वृषाकपिः कारणोपात्तदेहश्च कारणातीतविग्रहः अनीश्वरो अमृतः प्राणः प्राणायामपरायणः विरुद्धहन्ता वीरघ्नो रक्तास्य श्यामकन्धरः सुब्रह्मण्यो गुहः सुप्रीतो ब्रह्मण्यो ब्राह्मणप्रियः वंशवृद्धिकरो वेदवेद्यो अक्षयफलप्रदः इति श्री सुब्रह्मण्य अष्टोत्तर शतनाम स्तोत्रम्.